प्रसीद भगवन् ब्रह्मन् सर्वमन्त्रज्ञ नारद सौदर्शनं तु कवचं पवित्रं ब्रूहि तत्त्वतः। नारद उवाच शृणुष्येहा द्विजश्रेष्ठ पवित्रं परमाद्भुतं सौदर्शनं तु कवचं दृष्ट्या दृष्टार्थसाधकम्। कवचस्यास्य ऋषिर्ब्रह्मा छन्दोनुष्टुप्तदा स्मृतं सुदर्शन महाविष्णुर्देवता सम्प्रचक्षते। राम्बीजं शक्ति रद्रोक्ता ह्रीं क्रूं कीलकमिष्यते। शिरः सुदर्शन पातु ललाटं चक्रनायकः। ग्राणं पातु महाद्यैत्य रिपुरव्यातु दृशो मम। सहस्रारः श्रुतिं पातु कपोलं देववल्लभः। विश्वात्मा पातु मे वक्त्रं जिह्वां विद्यामयो हरिः। कण्ठं पातु महाज्वालः स्कन्धौ दिव्यायुधेश्वरः। भुजौ मे पातु विजयीकरौ कैटभनाशनः। षट्कोणसंस्थितः पातु हृदयं धामा मामकम्। मध्यं पातु महावीर्यः त्रिनेत्रो नाभिमण्डलम्। सर्वयुधमयः पातु कटिं श्रोणिं महाद्युतिः। सोमसूर्याग्निनयनः ऊरू पातु च मामकौ। गुह्यं पातु महामायो जानुनीतु जगत्पतिः। जङ्घे पातु मामजस्रम् अहिर्बुज्ञः सुपूजितः। गुल्फौ पातु विशुद्धात्मा पादौ परपुरन्ययः। सकलायुधसम्पूर्णः निखिलान्यं सुदर्शनः। य इदं कवचं दिव्यं परमानन्ददायिनम्। सौदर्शनमिदं यो वै सदा शुद्धः पठे नरः। तस्यार्थसिद्धिर्विपुला करस्था भवति ध्रुवम्। कूष्मण्डा चण्डभूताद्याः ये च दुष्टाः ग्रहाः स्मृताः पलायन्ते निशंहिताः वर्मणोऽस्य प्रभावतः। कुष्ठापस्मारगुल्माद्याः व्याधयः कर्महेतुकाः नश्यन्ते तन्मनिद्रापानात् सप्तदिनावधि। अनेकमन्त्रितामुख्यां तुलसीमूला संस्थितां ललाटे तिलकं कृत्वा मोहयेत्त्रिजगन्नरः। अनेकमन्त्रितामुख्यां तुलसीमूला संस्थितां ललाटे तिलकं कृत्वा मोहयेत्त्रिजगन्नरः। वर्मणोऽस्य प्रभावेन सर्वान् कामान् अवाप्नुयात्। वर्मणोऽस्य प्रभावेन सर्वान् कामान् अवाप्नुयात्। इति श्री भृगुसंहितोक्त श्रीसुदर्शन कवचं सम्पूर्णम्। प्रसीद भगवन् ब्रह्मन् सर्वमन्त्रज्ञ नारद सौदर्शनं तु कवचं पवित्रं ब्रूहि तत्त्वतः। नारद उवाच शृणुष्येहा द्विजश्रेष्ठ पवित्रं परमाद्भुतं सौदर्शनं तु कवचं
दृष्ट्या दृष्टार्थसाधकम् कवचस्यास्य ऋषिर्ब्रह्मा छन्दोनुष्टुप्तदा स्मृतम् सुदर्शन महाविष्णुर्देवता सम्प्रचक्षते राम्बीजं शक्ति रद्रोक्ता ह्रीं क्रूं कीलकमिष्यते शिरः सुदर्शन पातु ललाटं चक्रनायकः ग्राणं पातु महादैत्य रिपुरव्यातु दृशो मम सहस्रारः श्रुतिं पातु कपोलं देववल्लभः विश्वात्मा पातु मे वक्त्रं जिह्वां विद्यामयो हरिः कण्ठं पातु महाज्वालः स्कन्धौ दिव्यायुधेश्वरः भुजौ मे पातु विजयीकरौ कैटभनाशनः षट्कोणसंस्थितः पातु हृदयं धामा मामकम् मध्यं पातु महावीर्यः त्रिनेत्रो नाभिमण्डलम् सर्वयुधमयः पातु कटिं श्रोणिं महाद्युतिः सोमसूर्याग्निनयनः ऊरू पातु च मामकौ गुह्यं पातु महामायो जानुनीतु जगत्पतिः जङ्घे पातु मामजस्रम् अहिर्बुज्ञः सुपूजितः गुल्फौ पातु विशुद्धात्मा पादौ परपुरन्ययः सकलायुधसम्पूर्णः निखिलान्यं सुदर्शनः य इदं कवचं दिव्यं परमानन्ददायिनम् सौदर्शनमिदं यो वै सदा शुद्धः पठे नरः तस्यार्थसिद्धिर्विपुला करस्था भवति ध्रुवम् कूष्मण्डा चण्डभूताद्याः ये च दुष्टाः ग्रहाः स्मृताः पलायन्ते निशंहिताः वर्मणोऽस्य प्रभावतः कुष्ठापस्मारगुल्माद्याः व्याधयः कर्महेतुकाः नश्यन्ते तन्मनिद्राम् पानात् सप्तदिनावधि अनेकमन्त्रतामुख्यां तुलसीमूला संस्थितां ललाटे तिलकं कृत्वा मोहयेत्त्रिजगन्नरः अनेकमन्त्रितामुख्यां तुलसीमूला संस्थितां ललाटे तिलकं कृत्वा मोहयेत्त्रिजगन्नरः वर्मणोऽस्य प्रभावेन सर्वान् कामानवाप्नुयात् वर्मणोऽस्य प्रभावेन सर्वान् कामानवाप्नुयात् इति श्रीभृगुसंहितोक्त श्रीसुदर्शनकवचम् सम्पूर्णम्।